नामधेयस्य पुष्यमे नक्षत्रस्य सायकिरणायस्य रोहिणी नक्षत्रस्य विजयदुर्गनामधेयस्य स्वाति नक्षत्रस्य रागश्रीविद्यानस्य विशाखनक्षत्रस्य सायचरणाधेयस्य शतभिषानक्षत्रस्य सायवेङ्कटसारिकनाधेयस्य सायगुरुस्य भरद्वाजगोत्रभावस्य शिवरामनामधेयस्य आदिलक्ष्मणाधेयस्य कामेश्वरनाधेयस्य श्वेतनाधेयस्य सहगुरुम्बस्य यादवगोत्रभावस्य अनिरुद्धनाधेयस्य अर्चनानाधेयस्य श्रीधनाधेयस्य गिरिनाधेयस्य राहुलनाधेयस्य सहगुरुम्बस्य वसुनेलगोत्रोद्भवस्य राजरिजाधस्य सरितानाथस्य नरेनाथस्य दिव्यनाथस्य सहकुटुम्बस्य भरद्वाजगोत्रोद्भवस्य रमेशकुमारनाथस्य उषानाथस्य धीरजकुमारनाथस्य दीप्तिनाथस्य श्रवणचनाथस्य लक्ष्मीश्रेष्ठनाथस्य सहकुटुम्बस्य भार्गवगोत्रोद्भवस्य रवीन्द्रनाथस्य शैलजानाथस्य श्रीनाथस्य श्रीधनाथस्य सहकुटुम्बस्य अस्य गोत्रोद्भवस्य भरद्वाजगोत्रोद्भवस्य चन्द्रमौलिनाथयस्य श्रीमान् चन्द्रमौलिनाथस्य श्रीवाणीनाथयस्य मल्लिकानाथयस्य साई विश्वनाथनाथस्य दावजनाथयस्य निबिरानाथयस्य साई चन्द्रनाथयस्य मोहननाथयस्य सहकुटुम्बस्य अस्तिनाथस्य गोत्रोद्भवस्य गुरुपादगोत्रोद्भवस्य रामलिङ्गारनाथयस्य शारदाज्ञानस्य दीप्तिकारज्ञानस्य ऋतिकारज्ञानस्य सहकुटुम्बस्य एर्वागोत्रोद्भवस्य तिरुपतिनाथस्य मन्दिरनाथस्य श्रीनिधिनाथस्य श्रीशान्तनाथस्य सहकुटुम्बस्य पुनर्गोत्रोद्भवस्य मल्लेशनाथस्य ज्योतिनाथस्य अनुषाणस्य सहकुटुम्बस्य नृसिंहगोत्रोद्भवस्य पन्नाश्रीनिवासराजनाथस्य श्रुतरामनाथस्य दुर्गानाथस्य मनीषनाथस्य मनीषनाथस्य हवासनाथस्य सहकुटुम्बस्य द्वादशगोत्रोद्भवस्य रघुरामकृष्णशर्मनाथस्य रमादेवीनाथस्य साई कौशिकशर्मनाथस्य साई कचरनाथस्य सहकुटुम्बस्य भरद्वाजगोत्रोद्भवस्य रेणुकाबाईनाथस्य आनन्दसिंहनाथस्य निहारिकानाथस्य परिमितानाथस्य वैभवनाथस्य सुरेन्द्रनाथस्य अनिच्छिन्नाथस्य सहकुटुम्बस्य वदनोलगोत्रोद्भवस्य इन्द्रारणाथस्य प्रशान्तिनाथयस्य सायनरसिंहरेड्याथस्य कमलकान्तरेड्याथस्य सहकुटुम्बस्य अस्यमानस्य गोत्रोद्भवस्य ज्येष्ठगोत्रोद्भवस्य रमेशनाथस्य सहकुटुम्बस्य परेशगोत्रोद्भवस्य पार्वगोत्रोद्भवस्य रमेशरेड्याथस्य काव्यरेड्याथस्य अभिरेड्याथस्य सहकुटुम्बस्य भैरवगोत्रोद्भवस्य भानुश्रीनाथयस्य सहकुटुम्बस्य दर्पगोत्रोद्भवस्य श्रीनिवासनाथस्य अनिलनाथस्य अविनाथनाथस्य देवाशनाथयस्य सहकुटुम्बस्य अविनाथनाथस्य देवाशनाथयस्य सहकुटुम्बस्य वार्पगोत्रोद्भवस्य रविरामकृष्णशर्मनाथयस्य सहकुटुम्बस्य बलिषट्गोत्रोद्भवस्य रेवन्तनाथस्य अनितनाथयस्य आराधनाथयस्य सहकुटुम्बस्य षट्गोत्रोद्भवस्य रामुलनाथयस्य नीलाम्बरनाथस्य कमलानाथस्य शङ्करनाथस्य सागरनाथस्य उमागौतमनाथयस्य सहकुटुम्बस्य पराशरगोत्रोद्भवस्य महितजोषिनाथयस्य कवितानाथयस्य सहकुटुम्बस्य वेदनालगोत्रोद्भवस्य विनयशङ्करनाथयस्य शिरीषनाथयस्य विनयशङ्करनाथयस्य शिरीषरणाथयस्य आदर्शनाथस्य अक्षरानाथयस्य अक्षरारणाथयस्य सहकुटुम्बस्य श्रीवानस्य गोत्रोद्भवस्य रङ्गटूरुगोत्रोद्भवस्य पापरेड्याथयस्य यादवनाथयस्य वेङ्कटरेड्याथयस्य पल्लविनाथयस्य जयन्तरेड्याथयस्य धनेशरेड्याथयस्य सहकुटुम्बस्य मुकुनेलगोत्रोद्भवस्य लक्ष्मीनरसिंहरेड्याथयस्य पल्लविनाथयस्य भद्रभूषणनाथस्य साई नमग्नाथयस्य रामरेड्याथयस्य सहकुटुम्बस्य ब्रह्मगोत्रोद्भवस्य शिवदेवगौटाथयस्य लक्ष्मीप्रसन्नाथयस्य सहकुटुम्बस्य अगस्त्यमहर्षिगोत्रोद्भवस्य सत्यनारायणाथयस्य सुवर्णनाथयस्य यशवन्तनाथयस्य सहकुटुम्बस्य अस्य जमानस्य गोत्रोद्भवस्य गोत्रोद्भवस्य सन्तोषनाथस्य श्रवणनाथस्य निवानार्यनाथयस्य सहकुटुम्बस्य पाडावलगोत्रोद्भवस्य। वरलक्ष्मीनाथस्य भानुजनाथस्य वैष्णवस्य सगुरुमस्य आद्रशगोत्रभवस्य रविकिरणाथस्य राजानाथस्य राजश्रीनाथस्य राजश्रीनाथस्य हितांशनाथस्य यशवन्तनाथस्य सह गुरुं यशवन्तनाथस्य सत्यनाथस्य सह कुटुम्बस्य अस्य गोत्रोद्भवस्य कौशिकगोत्रोद्भवस्य अनुराधनाथस्य कौशलगोत्रोद्भवस्य अनुराधनाथस्य श्वेतनाथस्य ऋत्विक्शर्मणाथस्य सात्विक्शर्मणाथस्य सह कुटुम्बस्य गोत्रोद्भवस्य विजयलक्ष्मीनाथस्य श्रीकान्तनाथस्य उषानाथस्य शङ्करप्रणयनाथस्य सीतारामायस्य प्रज्ञानाथस्य सह कुटुम्बस्य मयसगोत्रोद्भवस्य सरोजनाथस्य मैत्र्याथस्य सह कुटुम्बस्य पराशरगोत्रोद्भवस्य मिलन् जोशीनाथस्य कवितानाथस्य अभयनाथस्य मोहितनाथस्य प्रभानाथस्य सह कुटुम्बस्य पराशरगोत्रोद्भवस्य श्रीनिवासनाथस्य गीतानाथस्य सन्तोषमानस्य मैथिलीनाथस्य अखिलकुमारनाथस्य सह कुटुम्बस्य विपरिषद्गोत्रोद्भवस्य बाम्बलप्रकाशनाथस्य ललितानाथस्य वेणुनाथस्य वाणीनाथस्य श्रीवर्धनाथस्य श्रीविभानाथस्य सह कुटुम्बस्य भरद्वाजगोत्रोद्भवस्य वेङ्कटलक्ष्मणसूर्यप्रकाशनाथस्य माधविनाथस्य नकुलनाथस्य वकुलनाथस्य सह कुटुम्बस्य भारतगोत्रोद्भवस्य वेङ्कटसामशिवरानाथस्य लक्ष्मीश्रीनाथस्य वैष्णवीनाथस्य सह कुटुम्बस्य वैष्णवनाथस्य सह कुटुम्बस्य बालबालगोत्रोद्भवस्य सुधाकृष्णनाथस्य अरविन्दनाथस्य सह कुटुम्बस्य उपनीलगोत्रोद्भवस्य पुरुषोत्तरनाथस्य सुकन्यानाथस्य अश्विनाथस्य दीप्तिनाथस्य सह कुटुम्बस्य अस्य गोत्रोद्भवस्य कौशिकगोत्रोद्भवस्य उमाशङ्करनाथस्य श्रीनिवासशर्मानाथस्य फणेश शेषफणिनाथस्य विजयलक्ष्मीनाथस्य सह कुटुम्बस्य श्रीवत्सगोत्रोद्भवस्य वेङ्कटश्रीनिवासकुमारशर्मानाथस्य रमणीयनाथस्य सत्यवेङ्कटसुब्रह्मण्यशर्मनाथस्य सह कुटुम्बस्य बलबालगोत्रोद्भवस्य सुधाकरणाथस्य अरविन्दनाथस्य सह कुटुम्बस्य क्षेम सैतर्यवीर्योजमहेश्वर्य वृत्य चतुर्भिधकुलपुरुषाद्यर्थं श्री सदाशिवदेवता धनकनक वस्तुवाहन मोक्षाभिवृद्ध्यर्थं आयुरारोग्याभिवृद्ध्यर्थं श्री सदाशिवदेवता सेवानस्य गोत्रोद्भवस्य अम्नलगोत्रोद्भवस्य रवीन्द्ररेड्डिनाथस्य कवितानाथस्य स्फूर्तिनाथस्य सुशान्तरेड्डिनाथस्य सह कुटुम्बस्य क्षेमसैधर्यवीर्यसहस्राक्ष अवोयत्वनहं तेभ्यो कर्णमः प्रमोचनसभ्यरात्मयोज्यां याक्षदेहसैषः परातभोप वादिधनसहं सहस्राक्षदेशे शरी हल्यानां खाश्वणस्वणभ प्रयोक्षसनासंभगैः यादे यादे हेतुष्टवहसे तयास्मान् विश्वस्मदेवभुजा नमस्ते स्वहनदुष्टवे भाभ्यां धर्म भाभ्यां नमः परिधर्मणेतरस्मान्मत्वदः अथो स्वरे नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्र्याग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जय सर्वे सदा सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यवाहवे सेनान्ये शान्तये नमो नमः वृक्षेभ्यो हरकेशेभ्यो पशूनामदये नमो नमः सस्मिन् नमो नमः बभ्लुषाय विव्याधिन्येनामदये नमो కొద్ది కొద్దిగా వస్తున్నాయి। శయానేభ్యश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभावद्भ्यश्च वो नमो नमः अश्वेभ्यो अश्वद्भ्यश्च वो नमः नमः व्याधिनेभ्यो विविध्यन्तेभ्यश्च वो नमः औगणाभ्यः सुखभदेभ्यश्च वो नमो नमः गुत्सेभ्यो गुत्थपदेभ्यश्च वो नमः व्रतेभ्यो व्रतभ्यश्च वो नमो नमः गणेभ्यो गणपतिभ्यश्च वो नमो नमः विरोपेभ्यः विश्वरपेभ्यश्च वो नमो नमः महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमः अर्थेभ्यो अर्थेभ्यश्च वो नमो नमः अर्थेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनाभ्यश्च वो नमो नमः क्षत्रभ्यः सङ्गृहीतेभ्यश्च वो नमो नमः स्तक्षभ्योऽर्धकालेभ्यश्च वो नमः नमः कुलालेभ्यः कर्मरेभ्यश्च वो नमः पुण्यष्टेभ्यो नशदाभ्यश्च वो नमः श्वद्भ्यः धनवद्भ्यश्च वो नमः मृगेभ्यः श्वनेभ्यश्च वो नमो नमः श्वभ्यः श्वपतिभ्यश्च वो नमः नमः व्याधिनेभ्यो वतेभ्यश्च नमो भवाय रुद्राधर्मश्रवाय च पशुपतये च नमो नीलग्रीवाय च श्रीगण्ठाय च नमः कवर्दिने च विप्तयेशाय च नमः सहस्राक्षाय च शतधन्वने च नमः गिरिशाय च विष्टाय नमः मेदृष्टमाय च यशुमदे च नमः ह्रस्वाय च वामनाय च नमः वदेशवर्षीयसे च नमः। वृद्धाय च संवर्धने च नमो अग्र्याय च प्रथमाय च नमः आशवेदाय शीघ्र शीघ्र।